इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी जर्मनदेशीयः शासनाध्यक्षः ओलाफ शोल्ज इत्येषः च सप्तमस्य अन्तासर्वकारीय परामर्शस्य सहाध्यक्षतां कृतवन्तौ। भारत जर्मनी देशाभ्याम् अनेकेषु सहभागिता सहमतिपत्रेषु हस्ताक्षरं कृतम्। ओडिशा राज्यस्य अनेकेषु भागेषु अतिवृष्टिः जायमानास्ति, यतो हि दाना इत्याख्यः चक्रवातः समागतः। साहाय्योद्धारकार्याणि तत्र विधीयन्ते। झारखण्ड विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कन प्रक्रिया अद्य सम्पन्ना। केन्द्रप्रशासनेन वायुप्रदूषणम् अभिलक्ष्य राज्यप्रशासनानि व्यवस्थाः कर्तुम् आदिष्टानि। अपि च क्रिकेट प्रतिस्पर्धायां न्यूजीलैण्डदलं द्वितीया निकषस्पर्धायाम् अद्य पुणे नगरे 1,300 धावनाङ्कैः अग्रत्वं भजति। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी जर्मनी देशीयः शासनाध्यक्षः ओलाफ शोल्ज इत्येषः च अद्य मध्याह्ने नवदिल्ल्यां सप्तमस्य अन्तासर्वकारीय परामर्शस्य IGC इत्येतस्य सम्मेलनस्य सहाध्यक्षतां कृतवन्तौ। IGC इति एका सम्पूर्ण सर्वकारीय संरचनास्ति, यस्याः अन्तर्गतम् उभयोः देशयोः मन्त्रिणः स्वलक्षितेषु कर्तव्ययुतक्षेत्रेषु चर्चां कुर्वन्ति। अपि च विचारविमर्शानां परिणामाः प्रधानमन्त्रिणे शासनाध्यक्षाय च प्रस्तुवन्ति। कार्यक्रमं सम्बोधयन् अत्रावसरे प्रधानमन्त्री श्रीमोदी उक्तवान् यत् उभौ देशौ 2020 वर्षे जाते एकस्मिन्नेव सम्मेलने द्विपक्षीय सहयोगाय महत्वपूर्ण निर्णयाः स्वीकृतवन्तौ। विगतद्वये वर्षे रणनीतिक सम्बन्धानां विभिन्नक्षेत्रेषु अभूतपूर्व प्रगतिरपि जाता। अत्रावसरे प्रधानमन्त्रिणा नरेन्द्रमोदिना सूचितं यत् जर्मनी देशेन कुशल भारतीय व्यावसायिकानां वार्षिकं पारगमनानुमतिपत्रस्य आरक्षणं 20,000तः 90,000 यावत् वर्धयितुं निर्णयः कृतः अस्ति। भारत की स्किल्ड मैन पावर पर जर्मनी ने जो भरोसा जताया है वो अद्भुत है। जर्मनी ने स्किल्ड भारतीयों के लिए हर वर्ष मिलने वाले वीजा की संख्या 20,000 से बढ़ाकर 90,000 करने का फैसला किया है। मुझे विश्वास है कि इससे जर्मनी की ग्रोथ को नई गति मिलेगी। प्रतिभा प्रौद्योगिकी नवाचार अवसंरचनाः च भारतस्य विकासस्य साधनानि सन्ति इत्यपि प्रधानमन्त्री अवदत्। असौ अग्रे ख्यापितवान् यत् अद्यतनीयं भारतं लोकतन्त्रस्य जनसांख्यिक्यः आग्रहस्य दत्तांशस्य च चतुर्षु दृढस्तम्भेषु स्थितमस्ति। भारत जर्मनी देशयोः सम्बन्धः प्रत्येकस्मिन् स्तरे सुदृढो भवति। अपि च एतत् भारत जर्मनी रणनीतिक सहभागित्वस्य 25तमं वर्षमस्ति। आगामिनः इतोऽपि 25 वर्षाणि अस्मै सम्बन्धाय नूतनम् औन्नत्यं ददति इति। भारत जर्मनी स्ट्रेटेजिक पार्टनरशिप का 25वां वर्ष है। अब आने वाले 25 वर्ष इस पार्टनरशिप को नई बुलंदी देने वाले हैं। हमने आने वाले 25 वर्षों में विकसित भारत का एक रोड मैप बनाया है। मुझे खुशी है कि ऐसे महत्वपूर्ण समय में जर्मन कैबिनेट ने फोकस ऑन इंडिया डॉक्यूमेंट रिलीज किया है। विश्व की 2 सशक्त डेमोक्रेसी, विश्व की 2 लीडिंग इकोनॉमी साथ मिलकर कैसे फोर्स फॉर ग्लोबल गुड बन सकती है, फोकस ऑन इंडिया डॉक्यूमेंट में उसका ब्लूप्रिंट है। श्री मोदी अग्रे अवदत् यत् अद्य भारतं विविधीकरणस्य संकटनिवारणस्य च बृहत्तमं केन्द्रं जायमानम् अस्तीति। सः इदमपि अवदत् यत् भारत प्रशान्त क्षेत्रं विश्वस्य भविष्यस्य कृते अतीव महत्वपूर्णम् अस्ति। जर्मन व्यापारस्य 18मे एशिया प्रशान्त सम्मेलने निजभाषणसमये जर्मनदेशीयः शासनाध्यक्षः ओलाफ शोल्ज इत्येसौ प्रोक्तवान् यत् भारतं विश्वस्य बृहत्तमं लोकतन्त्रं द्रुतगत्या वर्धमाना प्रमुखा अर्थव्यवस्थापि अस्ति। अनेन भारत जर्मनी देशयोः मध्ये समन्वयं वर्धयितुमपि बलं दत्तम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः
वंचितवर्गस्य सेवाः प्राधान्यं दातुं चिकित्सा विद्यार्थिभिः आग्रहं कृतवती। राष्ट्रपतिः अवोचत् यत् दूरस्थेषु क्षेत्रेषु निवसतां जनानां कल्याणार्थं नवीनतमानां चिकित्सा तन्त्राणाम् उपयोगः करणीयः इति। रायपुरस्य अखिल भारतीय आयुर्विज्ञान संस्थानस्य एम्स इत्येतस्य रायपुरस्य दीक्षान्त समारोहं सम्बोधयन्ती राष्ट्रपतिः उक्तवती यत् गत 10 वर्षेषु देशवासिनां कृते सार्वत्रिक स्वास्थ्य व्याप्तिं प्रदातुं बहवः उपायाः कृताः सन्ति। छत्तीसगढ़स्य राज्यपालः रामेन्डेका इत्ययं मुख्यमन्त्री विष्णुदेव साई इत्येषः च अस्मिन् अवसरे उपस्थितौ आस्ताम्। इतः पूर्वं राष्ट्रपतिः छत्तीसगढ़स्य 2 दिवसीय यात्रार्थं रायपुरं प्राप्तवती। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। ओडिशा पश्चिमबंगाल राज्ययोः अनेकेषु भागेषु अतिवृष्टिः जायमाना अस्ति, यतोहि दाना इत्याख्यः चक्रवातः समागतः। एषः चक्रवातः ह्यः रात्रौ ओडिशातटे भीतरकनिका राष्ट्रियोद्यान धामरा इत्यनयोः मध्ये क्षेत्रयोः मध्ये प्रविष्टः, येन हि सस्यानि, विद्युत्स्तम्भाः, वृक्षाः च क्षतिग्रस्ताः जाताः। साम्प्रतं यावत् जनजीवनं प्रभावितं नैव जातम्। मुख्यमन्त्री मोहन चरण मांझी इत्यसौ अद्य प्रातः भुवनेश्वरे क्षतिग्रस्त वस्तूनां साहाय्योद्धार प्रयासानां च समीक्षां कृतवान्। तत्रैव पश्चिमबंगाल राज्यस्य विभिन्नेषु जनपदेष्वपि नैरन्तर्येण प्रातः आरभ्य वृष्टिः भवत्येव। भारत ऋतुविज्ञान विभागेन उद्घोषितं यत् अयं चक्रवातः साम्प्रतं दुर्लभं जातम्। आकाशवाण्या सह सम्भाषमाणः ऋतुविज्ञान विभागस्य महानिदेशकः डॉ मृत्युञ्जय महापात्राः सूचितवान् यत् चक्रवात प्रभावेन ओडिशा पश्चिमबंगाल राज्ययोः भागेषु अद्य महती वृष्टिः भवति। तिरुवनन्तपुरम, कोट्टायम, इडुक्की, एर्णाकुलम, त्रिशूर जनपदेभ्यः नारंग वार्णिकी जनसंचेतना प्रसारिता विभागेन। झारखण्ड विधानसभा निर्वाचनस्य प्रथमचरणाय नामांकन प्रक्रिया अद्य सम्पन्ना। एतस्मिन् प्रथमे चरणे राज्यस्य 43 नैर्वाचनिक क्षेत्रेभ्यः नवम्बर मासस्य 13 दिनांके मतदानं भविष्यति। पूर्व मुख्यमन्त्री चम्पई सोरेनः सरायकेलातः, आजसूदल प्रमुखः च सुदेश कुमार महतो इत्यसौ सिल्लीतः स्वनामांकन पत्रं पूरितवन्तौ। पूर्वमन्त्री राधाकृष्ण किशोरः छतरपुर विधानसभा क्षेत्रात् स्वीय नामांकन पत्रं पूरितवान्। नामांकन पत्राणाम् अनुसन्धेय कार्यम् अस्य मासस्य 28 दिनांके अथ च नामांकन प्रत्यावर्तनं 30 दिनांकं यावत् प्रत्याशिनः कर्तुं शक्नुवन्ति। तत्रैव आदर्श आचार संहितायाः उल्लंघनाय साम्प्रतं 14 प्राथमिक्यः समंकिताः। आगामिनं दीपावली पर्व छठ पूजोत्सवं च अभिलक्ष्य यात्री सम्मर्दं दूरीकर्तुं रेलमन्त्रालयेन 7,000 यावत् विशिष्ट रेलयानानि प्रचाल्यन्ते। रेलमन्त्री अश्विनी वैष्णवः नवदिल्ल्याम् अवदत् यत् एतैः विशिष्ट रेलयानैः प्रतिदिनं प्रायः 2 लाखं यावत् यात्रिणः यात्रां कर्तुं शक्नुवन्ति। असौ अवदत् यत् अस्मिन् वर्षे विशिष्ट रेलयानानां संख्या 7,000 यावत् वर्धितं, यत् हि गतवर्षे 4,500 यावदेव आसीत्। प्रधानमन्त्री नरेन्द्र मोदी आगामिनि रविवासरे स्वीये मन की बात इत्यस्मिन् कार्यक्रमे देशवासिभिः साकं विचारविनिमयं करिष्यति। मन की बात इति मासिक कार्यक्रमस्य इदं 15,100 संस्करणं भविष्यति। अपि च क्रिकेट प्रतिस्पर्धायां न्यूजीलैण्ड दलेन पुणे नगरे भारतं विरुध्य द्वितीय निकषस्पर्धायाः द्वितीये पर्याये 5 क्रीडकानां हानिपुरस्सरं 98,100 धावनांकाः निर्मिताः। अतिथिदलं साम्प्रतं 1,300 धावनांकैः अग्रत्वं भजते। इति वार्ताः।